च आनन्दम् परब्रह्मेति योनिः ऋतु सुदर्शनकाल इति निर्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्र नाम जपे विनियोगः ध्यानम् भूत भव्य भूत भूत श्रीमान् सर्वोर्भूताम्भवोपावनोभक्ता प्रभवप्रभुरीश्वरः स्वयम् कोशम्भोरादित्या पुष्कराक्षोमः अप्रमेयो ऋषीकेश पद्मनाभो मरप्रभुः विश्वकर्मा विक्रमक्रमः अनुत्तमो दुरातश्च कृतज्ञा कृतिरा सुरे कर्मेश्वर सिद्धा सिद्धि सर्वाभिच्युतः वृषा कठिलनेयात्मा सर्वयोगः कुण्डली काशो वृष कर्मा वृषाकृतिः रुद्रो बहुशिरा भद्रो विश्वयो निश्रुचिश्रवा अमृतशाश्वतस्तान् विश्वसेनो जनाजन वेदो वेद विद्यक्षा सुसुराध्यक्ष धर्माक्षता चतुरात्